हरि शतं जीव शरदो वर्धमानित्यभिनिगमो भवति शतमिति शतं दीर्घमायुः मरुदेन वर्धयन्ति शतमेवमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्य तेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति वृषशैलाधिपदेव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः हरिशैलाधिपदेव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुरारोग्य ऐश्वर्यधनधान्यपुत्रपौत्राभिवृद्धिरस्तु ये व्यवहाराः व्यापाराः अत्यन्त आनुकूल्यता फलप्रसारसिद्धिरस्तु देशोऽयं निरुपद्रवोऽस्तु धार्मिको विजयी भवतु समस्तसन्मङ्गलानि सन्तु उत्तरोत्तराभिवृद्धिरस्तु सकलकल्याण समृद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु। Dear Bhagavad Bandhus, we wish you a very happy and prosperous calendar new year to all of you. This new year will bring fulfillment of all your wishes and eradicate all the problems what we are facing right now. May God bless you. Thank you and God bless you.